This meeting is being recorded. अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसर्गतत्पदपरोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विद्युतं मोहनमिदं तमोजेनापास्तं सहि विजयते यामुनमुनिः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। श्रीमद्वेदार्थसंग्रहे क्रमप्राप्तः त्रयस्त्रिंशो वर्गः। तत्र इतरमतेषु त्रिष्वपि अभेदश्रुत्यर्थस्य अन्वयः न भवति। अभेदश्रुतीनाम् अन्वयो भवतीव भाति, परन्तु तत्र दोषपूर्णता एव दृश्यते इत्युपपादयन्ति। यद्यपि ह्यः एव एषोऽपि विषयः उपपादितः, तथापि किञ्चिदिव त्रिष्वपि मतेषु अभेदश्रुत्यर्थस्य दुष्टत्वं कीदृशं भवति इति तु इदानीम् आलोकयामः। इतरेषु पक्षेषु सामानाधिकरण्यहानिः ब्रह्मणः सदोषता च स्यात्। श्रुतौ अभेदश्रुतौ यत् सामानाधिकरण्यं वर्तते तत् सामानाधिकरण्यम् इतरेषु पक्षेषु अन्वयं न प्राप्नोति। न केवलं तावदेव ब्रह्मणि सदोषता च भवति, दोषदुष्टत्वमपि अपरिहार्यं भवति। एतदुक्तं भवति इति तदपि अग्रे स्वतः एव उपपादयन्ति। ब्रह्मैव एवमवस्थितम् इत्यत्र एवं शब्दार्थभूतप्रकारतयैव विचित्रचेतनाचेतनात्मकप्रपञ्चस्य स्थूलस्य सूक्ष्मस्य च सद्भावः तथा च बहुस्यां प्रजायेया इत्ययमर्थः सम्पन्नो भवति। तस्यैव ईश्वरस्य कार्यतया कारणतया च नानासंस्थानसंस्थितस्य संस्थानतया चिदचिद्वस्तुजातमवस्थितम् इति। इतरेषु पक्षेषु शंकर भास्कर यादव प्रकाश पक्षेषु सामानाधिकरण्यहानिः तत्त्वमसि अयमात्मा ब्रह्मा अहं ब्रह्मास्मि ऐतदात्म्यमिदं सर्वम् इत्यादिरूपेण उपपाद्यमान सामानाधिकरण्यं हानिं प्राप्नोति, आहतं भवति। ह्यः प्रोक्तमपि शाङ्कराः तत् परं ब्रह्मैव त्वं ब्रह्मैव अहम्
इति अभेदश्रुत्यर्थप्रतिपादनवेलायां तत् त्वं पदयोः अर्थोपवर्णनञ्च सर्वज्ञत्वादिविशिष्टं चैतन्यम् अज्ञत्वादिविशिष्टं चैतन्यं तयोः द्वयोः अपि असि इत्यनेन अभेदः उच्यते। स च अभेदः तत् त्वं पदार्थयोः न सम्भवति। तत्पदविरुद्धार्थप्रतिपादनमेव त्वं पदे वर्तते। अज्ञत्वादिविशिष्टे विशिष्टं चैतन्यमिति। अतः उभयत्रापि समानरूपेण विद्यमानः अर्थः चैतन्यमिति। तत्र एकः भागः त्यक्तव्यः, भागत्यागलक्षणा। तत्पदस्य चैतन्ये लक्षणा, त्वंपदस्य चैतन्ये लक्षणा। सर्वज्ञत्वम् अज्ञत्वम् इति उभयमपि त्यज्यते। लक्षणायां भागत्यागः इत्येवं रूपेण एकः अन्यः प्रमेयविशेषः अपि दार्शनिकैः कैश्चिद्भिरपि अनङ्गीकृतः एकः अंशः एभिः उपादाय उपपादनीयम् आपतितम्। पूर्वजैः न्यायादिदार्शनिकैः भागत्यागलक्षणा परन्तु न अङ्गीकृता एव, कुत्रापि न निरूपितापि। तत्तादृशी विनूतनव्यवस्था काचन अत्र प्रकल्प्य उपपादनीयम् आपतितम्। अतः विशेषणार्थो यो वर्तते सर्वज्ञत्वम् एवञ्च किञ्चिज्ञत्वम्, तदुभयं परित्यज्य चैतन्यमात्रे अर्थः लक्षणा इत्येवं रूपेण उपादाय अर्थः उपपादनीयः भवति। तदेव त्वम् इति। तदेव त्वम् इत्येवं रूपेण उच्यते चेदपि त्वम् इत्यनेन अज्ञत्वविशिष्टं चैतन्यं तेन सह अभेदप्रतिपादनेन अज्ञत्वविशिष्टे विद्यमान दोषाः अज्ञत्वादयः परे ब्रह्मणि सर्वज्ञत्वादिविशिष्टे परे ब्रह्मणि सम्भवत्येव। दोष असंस्पर्शः अपि कथमपि सुतराम् उपपादयितुं शक्यो न भवति। अस्मत्पक्षे तु सम्पूर्णस्य प्रपञ्चस्य परमपुरुषवैभवरूपविशेषणरूपत्वात् चेतनाचेतनयोः द्वयोः अपि प्रकाररूपत्वात् कारणावस्थायां कार्यावस्थायां च उभयत्रापि प्रकारत्वं तस्य वर्तते एव इति कृत्वा परिणामादिदोषाः ये भवन्ति, विकारादयः ये भवन्ति, तत्सर्वं शरीरे एव भवति। यथा अस्माकं पाञ्चभौतिकं शरीरं तत्र आत्मरूपेण वयम् आत्मानः स्मः। आत्मा तु निर्दुष्टः, तत्र कोऽपि विकारो न भवति। परन्तु एतस्मिन् शरीरे विशेषणभूते शरीरे पाञ्चभौतिके देहे बाल्य यौवनस्थाविरादि विकाराः भवन्ति। तथा परमपुरुषे विकारो नास्ति, सः निर्दुष्टः। तस्य विशेषणभूतः योऽयं प्रपञ्चः वर्तते, चिदचिदात्मकः प्रपञ्चः, तयोरेव विकारता, तयोरेव परिणामः, तेष्वेव दोषः। परमपुरुषस्तु निर्दुष्टः। प्रकारप्रकारिणोः अभेदोऽपि लोके वर्तते। अहम् इत्येवं रूपेण अहम् इदं पाञ्चभौतिकं देहमेव प्रदर्श्य अहंत्वेन रूपेण अहम् एतत् शरीरविशिष्टं माम् एव निर्दिश्य वच्मि। तादृशं व्यवहारोऽपि लोकेऽपि अस्ति।
अतः तत् परं ब्रह्म त्वम् इत्येवं रूपेण एतद् आत्मशरीरः परमपुरुषः तयोः द्वयोः अपि अभेदः शक्यः असि इत्येवं रूपेण। अतः एतादृश शरीरशरीरिभावकृत अभेदव्यवहारः यः लोके विद्यमानः एव सर्वानुभवः सिद्धः वर्तते तत्तादृशस्य अङ्गीकारात् अस्मत्पक्षे तादृशस्य दोषस्य सम्भवः नास्ति। परन्तु शाङ्कर यादव भास्कर पक्षेषु एतादृश दोषवैशिष्ट्यं तदपि ते चिन्मात्रं परं ब्रह्म स्वगत अविद्यया एव प्रपञ्चरूपेण भवति इत्येवं रूपेण उपपादयन्ति। ताम् अविद्यामपि परमपुरुषे परमार्थतया अङ्गीकुर्वन्ति। अतः अविद्यादिदोषदूषितत्वं ब्रह्मणि कथमपि परिहर्तुं न शक्यते। विद्यमानं तु तत्त्वम् एकमेव, तदेव परं ब्रह्म प्रपञ्चरूपेण भवति स्वगत अविद्यया। तर्हि स्वगत अविद्या इति चेत् ब्रह्मैव एकमेव तस्मिन् विद्यमाना अविद्या इति चेत् दोषदूषितत्वमेव। अज्ञानरूपदोषाश्रयत्वं सदोषता कथमपि अपरिहार्या भवति। भास्करः जीवब्रह्मणोः तयोः द्वयोः अपि अभेदमेव अङ्गीकुर्वन्ति। तत् परं ब्रह्म समस्तकल्याणगुणविशिष्टम् इदञ्च परं ब्रह्म अज्ञत्वादिविशिष्टम्। अतः तयोः द्वयोः अपि अभेदप्रतिपादनेन अज्ञत्वादिदोषाः परे ब्रह्मणि कल्याणगुणविशिष्टे परे ब्रह्मणि भवन्त्येव। शरीरशरीरिभावरूप तादृशः सम्बन्धः कश्चन श्रुत्युक्तः अङ्गीकृत्य उपपादनीयो भवति चेत् तदानीं क्लेशो नास्ति। परन्तु तत्तु नाङ्गीक्रियते, तत्सर्वम् अपारमार्थिकमेव इत्येवं रूपेण उपपादयन्ति। अपारमार्थिकमेव सगुणब्रह्मोपासनरूप अवस्थाविशेषे एव सगुणब्रह्मोपासनापेक्षयापि एका अन्या अवस्था निर्गुणब्रह्मोपासनरूपा इत्यादिरूपेण उपपाद्य तत्तादृश अवस्थाविशेषे परमार्थत्वेन रूपेण इदं किमपि न भवति इत्येवं रूपेण उपपाद्यमानत्वात् तादृशे ब्रह्मणि जीवगत अविद्यादिदोषसंसर्गः तत्पक्षेपि भास्करपक्षेपि अपरिहार्यः एव भवति। एवं सामानाधिकरण्यहानिरपि भवति। तत्त्वमसि इति उपपादनीयं, तदपि कथमपि उपपादन अर्हं न भवति। तत् समस्तकल्याणगुणाकरं ब्रह्म त्वम् अज्ञत्वादिविशिष्टं ब्रह्म अज्ञत्वादिविशिष्टः जीवः तयोः असीत्येवं रूपेण अभेदः अपि उपपादनीयः। सोऽपि उपपादन अर्हः न भवति। दोषदूषितत्वमपि आगतम्, अभेदप्रतिपादनमपि अशक्यं भवति। यादवप्रकाशमते तु जीवब्रह्मणोः अंशांशिभावः स्वीक्रियते। ब्रह्म अंशी, जीवः अंशः इति। अंशांशिभावस्वीकारेण
मृत्तिकया घटो भवति, मृत्तिकया शरावो भवति, ईश्वरेण प्रपञ्चः समुत्पद्यते। प्रपञ्चः ईश्वरस्य अंशः, यथा घटशरावादयः मृत्तिकायाः अंशाः तथा। तदानीम् अंशेन घटशरावादिना सह अंशिनः मृत्तिकायाः अभेदः न प्रतिपादनार्हः भवति। यतोहि मृत्तिकया जलाहरणादिकं न शक्यं, घटेन जलाहरणादिकं शक्यं। तादृशकार्यभेदस्यापि स्वतः एव विद्यमानत्वात् आकारभेदोऽस्ति, कार्यभेदोऽस्ति, स्वरूपभेदोऽस्ति। सम्पूर्णरूपेण प्रपञ्चः कारणात् ईश्वरात् अंशीत्येवं रूपेण विद्यमानात् सर्वथा भिन्नं भवति। तस्य अंशः इत्येवं रूपेण उच्यते चेत् अंशिनी अंशगतविकारादयः अपि भवन्ति। अंशी अपि अंशद्वयेन विशिष्टम् इत्येवं रूपेण अङ्गीक्रियते चेत् शरीरम् अङ्गीकृतमित्येव अर्थः। तदानीं तु अस्मत्पक्षे एव निवेशः, एवं तु नाङ्गीक्रियते। ईश्वरः अंशी, चेतनाचेतनरूपः अयं प्रपञ्चः अंशः, घटशरावादिवत् इत्येवं रूपेण उच्यते। तदानीं तु मृत्तिका घटादिकं यथा तस्य अंशिनः मृत्तिकायाः घटशरावादिकं यथा मृत्तिकायाः अंशरूपेण न भवति, विकारस्वरूपेण अवस्थानं भवति। यथा तस्य अंशांशित्वं न अङ्गीकर्तुं शक्यते, तथा परमपुरुषप्रपञ्चयोः अपि अंशांशिभावरूपेण स्वीकारः न शक्यो भवति। यदि अङ्गीक्रियते तदानीम् अंशगताः दोषाः अंशिनि अपरिहार्याः भवन्ति। अतः तत्तादृशः यादवप्रकाशपक्षः अपि अभेदश्रुतीनाम् अर्थोपपादने समर्थाः न भवन्ति। सर्वज्ञत्वादिगुणाः परमपुरुषे, तद्विरुद्ध अल्पज्ञत्वादि दुःखित्वादयः जीवे नाम अंशे इति विरुद्ध गुण उपपादनमेव तत्रापि भवति। तयोः द्वयोः अपि अभेदोपपादनम् अंशांशिनोः सर्वथा अशक्यं भवति। बलात् उच्यते चेत् ब्रह्मणि सदोषता। अतः कथमपि येषोऽपि पक्षः न साधीयः। तेन किम् उपपादनीयं तर्हि चेत् तदुपपादयन्ति। ब्रह्मैव एवम् अवस्थितम्, एवमिति चेत् प्रपञ्चरूपेण अवस्थितम्। इदं जगत् ब्रह्मैव नाम ब्रह्मैव एवं प्रपञ्चरूपेण अवस्थितम्। यतोहि तत् परं ब्रह्म स्वयं प्रतिज्ञां करोति। बहुस्यां प्रजायेयेति अहमेव चेतनाचेतन प्रपञ्चरूपेण बहु भवामि इति संकल्पं कृत्वा बहु भवति। अतः ब्रह्मैव एवम् अवस्थितम्। तर्हि एवम् अवस्थितम् इति चेत् ब्रह्मैव एवं प्रकाररूपेण विशेषणरूपेण प्रपञ्चरूपेण चिदचिदात्मरूपेण
विचित्र चेतनाचेतन रूपेण एकैकस्मिन्नपि चेतने वैचित्र्यं स्वभाव वैचित्र्यं भवानपि चेतनः अहमपि चेतनः मत्परितः अपि चेतनाः वर्तन्ते एकैकस्मिन् एकैकः स्वभावः अतः विचित्र स्वभाव विशिष्टाः चेतनाः अनेके जगतीतले विस्तारं प्राप्नुवन्ति विचित्र स्वरूपाः भौतिक स्वरूपेणापि चित्र विचित्र रूपेण भवन्ति अचेतनानि वस्तूनि घट शराव कुड्य कुसूलादि रूपेण भवनादि रूपेण महीधर पर्वतादि रूपेण वृक्ष तरु गुल्मादि रूपेण भिन्न भिन्न शरीर रूपेण वक्तुमेव न शक्यते इदम् इत्थम् एतादृशं तस्य स्वरूपमिति तत्तादृश रूपेण चित्र विचित्र रूपेण एकैकस्य वृक्षस्य एकैकं स्वरूपम् सर्वेषां वृक्षाणां मूलं भूमेः अधस्तात् भवति इत्येवं रूपेण वर्तते चेत् वटवृक्षस्य एव नास्ति भूमेरधस्तादपि भवति वृक्षशाखादिष्वपि तस्य मूलादिकम् अधस्तात् गच्छन्ति तादृशं वैचित्र्यम् अस्माकम् आचार्याः कथयन्तः आसन् सर्वत्रापि स्वभावः बीजम् इत्याकारकं तु फलस्य अन्तः भवति परन्तु सर्वं समानमेव सर्वत्रापि बीजं तु अन्तः एव भवति परन्तु एकं तादृशं तस्य बीजं तु बहिर्भवति फलं तु फलात् बहिः बीजं भवति तदेव गोडम्बी इत्येवं रूपेण उच्यते खलु तत् काजू इत्येवं रूपेण अत्र लोके व्यवहारः भवति तस्य बीजं तु बहिर्भवति एकः अपवादः नाम एष एव नियमः एवमेव इत्थमेव इत्येवं रूपेण न भवति वैचित्र्यं विचित्रता भिन्न भिन्न रूपेण भवति नाम नियमस्यापि अपवादः सिद्धः एव तादृशरूपेण परमात्मा सम्पूर्णं प्रपञ्चं विस्तारयति अतः स्वयमेव प्रपञ्चरूपेण चिदचिदात्मकप्रपञ्चरूपेण विस्तारं प्राप्नोति तदानीं चेतनाचेतनरूपेण प्रकाररूपेण अतः एवं ब्रह्मैव एवमवस्थितं प्रपञ्चरूपेण अवस्थितं स्वकीयप्रकाररूपेण चेतनाचेतनरूपेण अवस्थितं तदपि चित्रविचित्ररूपेण चेतनाचेतनप्रपञ्चः अयञ्च प्रपञ्चः स्थूलप्रपञ्चः यतोहि विकारं प्राप्नोति खलु चेतने जीवे स्वभावे विकारो भवति अचेतने एतेषु घटपटादिषु स्वरूपे एव विकारः भवति भिन्न भिन्न आकारेण भवन्ति अतः चेतनाचेतनप्रपञ्चः अयं स्थूलरूपेण भवति अयं प्रपञ्चः सूक्ष्मरूपेणापि भवति सूक्ष्मरूपेण इति चेत् कियत् सूक्ष्ममिति चेत् स्वां व्यक्तरूपेण प्रदर्शयितुमपि न शक्नोति व्यक्तमेव न भवति तथा एकीभावं प्राप्य एकस्मिन् तस्मिन् परे ब्रह्मणि अत्यंत सूक्ष्मरूपेण कारणरूपेण कारणशरीररूपेण अवस्थितं भवति अयं घटः अयं पटः अयं एतादृशः चेतनः इत्येव वक्तुं शक्यो न भवति तथा ऐक्यं प्राप्नोति एकतां भजते अतः तादृशं सूक्ष्मं तत् अतः ब्रह्मैव सूक्ष्मशरीरः कारणावस्थायां भवति ब्रह्मैव स्थूलशरीरः कारणावस्थायां प्रपञ्चावस्थायां विस्तृत प्रपञ्चावस्थायां भवति अतः प्रपञ्चस्य चेतनाचेतनप्रपञ्चस्य स्थूलस्य सूक्ष्मस्य च सद्भावः कारणं ब्रह्म इति चेत् सूक्ष्मप्रपञ्चः कार्यं ब्रह्म इति चेत् स्थूलप्रपञ्चः
नाम कारणावस्थायामपि तत् परं ब्रह्म सप्रकारम् अस्मद्विशिष्टमेव चेतनाचेतनविशिष्टमेव तत् परं ब्रह्म तत् विशेषणं खलु ओतप्रोतरूपेण तस्मिन् विशेषणं तु एकतां प्राप्य तस्मिन् भवत्येव अत एव वदन्ति निर्विशेषं वस्तु एकमपि न भवितुमर्हति नास्त्येव लोके इदं परं ब्रह्मापि चेतनाचेतनरूपविशेषणविशिष्टम् सूक्ष्मावस्थायां स्थूलावस्थायामपि सूक्ष्मता कियत् इति चेत् स्वां व्यक्तीकर्तुमपि न शक्नोति तथा सूक्ष्मं भवति ब्रह्मैव इत्येवं रूपेण उच्यते तावत् एकीभावः तावान् एकीभावः यथा कारणशरीरे पितरि सः पुत्रः तस्मिन्नेव विद्यमानः भवति मातरि एव विद्यमानः भवति माता इत्येव वक्तुं शक्यते तद्विना अन्येन एकेन चेतनेन सह सहितः इत्यपि वक्तुं न शक्यते एवं एकशरीरः तद्गर्भे एव भवति मातुः गर्भे एव विलसमानः भवति तस्मिन्नेव एकतां प्राप्नोति सः तस्मिन् एकः अपरः वर्तते इत्येवं रूपेणापि वक्तुं न शक्यः तथा एकभावं प्राप्य भवति खलु एवं रूपेण परमपुरुषे एषः चेतनः एकतां प्राप्य विद्यमानः भवति यथा मातृगर्भात् सः पुत्रः बहिरागत्य प्रपंचरूपेण विस्तारं प्राप्नोति एषः अपि चेतनः परमपुरुषशरीररूपेण विद्यमानः स्वभावेन विकारं प्राप्य विकासं प्राप्य विचित्ररूपेण स्वभावादिकं प्राप्य विस्तारं प्राप्नोति एवम् अचेतनमपि तादृशमेव तस्मिन्नेव विद्यमानं विस्तारं प्राप्नोति शरीररूपेण भवति प्रपंचरूपेण भवति तदानीमेव परमपुरुषः यत् स्वयं प्रतिज्ञां करोति बहुस्यां प्रजायेयेति अहमेव बहु भवेयम् अहमेव बहुरूपेण भूत्वा एवं रूपेण विस्तारं प्राप्नोमि इत्याकारक प्रतिज्ञा या कृता सा प्रतिज्ञापि तदानीमेव अन्विता भवति अतः स्पष्टयन्ति तथा च बहुस्यां प्रजायेयेति इत्ययमर्थः सम्पन्नो भवति कुतः तस्य ईश्वरस्य कार्यतया कारणतया च नाना संस्थान संस्थितस्य ईश्वरः कारणावस्थायां कार्यावस्थायामपि कारणावस्थायां तस्मिन्नेव एकस्मिन्नेव एकरूपेण भवति परन्तु तदानीमपि नाना संस्थानं चेतनादिकं निखिलमपि तस्मिन्नेव एकरूपेण भवति परन्तु इदम् एतादृशं संस्थानम् इति अवगन्तुं शक्यं न भवति नामरूप विभाग अनर्हम् इत्येवं रूपेण उपपादयन्ति कारणावस्थायां कार्यावस्थायां नाम्ना रूपेण च अभिव्यक्तिं प्राप्नोति अयम् एतन्नामकः अयं पदार्थः एतन्नामकः घटशरावादिरूपेण कुड्यकुतूलादिरूपेण पर्वतमहीधरादिरूपेण नाम्नापि उपपादन अर्हः भवति रूपेणापि भिन्न भिन्न रूपं प्राप्नोति अतः नाना संस्थान संस्थितः कारणावस्थायां कार्यावस्थायां
कारणावस्थायां नानासंस्थानसंस्थितः अपि एकवद्भावेन भवति। कार्यावस्थायां नानासंस्थानसंस्थितः अयं भिन्नभिन्नरूपेण प्रपञ्चरूपेण विस्तृतरूपेण विश्वरूपस्वरूपेण स्वां प्रकाशयति। परमपुरुषस्य विश्वरूपदर्शनमिति चेत् अन्यत् किमपि न, प्रपञ्चदर्शनमित्यर्थः। प्रकर्षेण पञ्चधातुः विस्तारं कथयति, पूर्णरूपेण विस्तृतः। विश्वरूपस्वरूपेण नानासंस्थानसंस्थितः, तस्य संस्थानरूपेण, तस्य परमपुरुषस्य संस्थानं किमिति चेत् चेतनाचेतनमेव। नानासंस्थानं संस्थानरूपेणैव एतत् चिदचिद्वस्तु भवति। अतः चिदचिद्वस्तु जातं, चितां जातम् अचितामपि जातं समूहः। चिदचिद्वस्तु जातं निखिलमपि एतस्य परमपुरुषस्य संस्थानं, संस्थानं नाम प्रकारः, विशेषणं, यच्च जातिः इत्येवं रूपेण तैः नैयायिकैः प्रोच्यते। जातिः इत्येवं रूपेण पृथग् नास्ति, संस्थानमेव जातिः इत्येवं रूपेण वयं वदामः। किं तत् चेतनाचेतन नाना संस्थानमेव, तस्मिन् सः ईश्वरः व्याप्य भवति, नियामकरूपेण भवति। अतः परमया कृपया सह नियामकरूपेण भवति। येनं चेतनं चेतनस्य कृते मार्गदर्शनं कर्तुमेव तत्र अवस्थितः सः अन्तर्यामिरूपेण, परमया कृपया अवस्थितः, शरीरीरूपेण अवस्थितः। अतः चिदचिद्वस्तु जातं निखिलमपि संस्थानरूपेण भवति। विकारः संस्थाने एव, ब्रह्मणि विकारो नास्ति। अतः निर्विकारश्रुतीनामपि परिरक्षणं भवति। यथा प्रकारे एव विकारः शरीरे पाञ्चभौतिके देहे एव बाल्य यौवन स्थाविरादि विकाराः, चेतने जीवे तु विकारो नास्ति, निर्दुष्टः ज्ञानस्वरूपः अयम्। तद्वत् चेतनाचेतनरूप संस्थाने एव विकारः, चेतने जीवे स्वभावे विकारः भवति, अचेतने एतस्मिन् स्वरूपविकारः भवति। सर्वचेतनाचेतन अधिष्ठितः अयं परमपुरुषः ईश्वरः, तस्मिन् कोऽपि विकारो नास्ति। निर्विकारश्रुतीनाम् अन्वयः तस्मिन् शरीरिणि परमपुरुषे। अतः निर्विकारश्रुतयः अपि परिरक्षिताः। ब्रह्म प्रकाररूपेण प्रपञ्चो भवति इति कृत्वा परमपुरुषस्य वैभवः अपि प्रदर्शितः। यद्यपि विशेषणं तु विशेष्यस्य वैभवद्योतकमेव भवति। अतः अयं सम्पूर्णः चिदचिदात्मकः प्रपञ्चः यो वर्तते, सः परमात्मनः वैभवस्वरूपः। विश्वरूपम् इति चेत् परमपुरुषस्य वैभवमेव खलु। ननु इति पुनः अग्रे आक्षेपः, तस्य समाधानञ्च तत् कथमिति अग्रिमे वर्गे आलोकयामः। मध्याह्नोत्तरकाले भवति चेत् तदानीमेव पश्यामः, अन्यथा श्वः। श्रीमते रामानुजाय नमः। तद्भागम् एकवारं पारायणं कुर्वन्तु। इतरेषु पक्षेषु